देवीनारायणीयम् दशकं 31 प्रामरि अवतारः। कश्चित् पुरा मन्त्रमुदीर्य गाय त्रीतिः प्रसिद्धम् दितिजोरुणाख्यः चिराय कृत्वा तप आत्मयोनेः प्रसादितादापवरानपूर्वान् स्त्रीपुंभिरस्त्रैश्च रणे द्विपादैः चतुष्पदैश्चाप्युभयात्मकैश्च अवद्यताम् देव पराजयम् च लब्ध्वा सदृप्तो दिवमाससाद रणे जिता दैत्य भयेन लोक पालैः सह स्वपदानि हित्वा देवादृता प्राप्य शिवम् रिपूणाम् सम्यग्वदोपायमचिन्तयंश्च तदा भवत्काप्य शरीरिणी वाग्भजेत देवीम् शुभमेव स्यात् दैत्योरुणो वर्धयति गायत्र्युपासनेनात्मबलम् त्वदृश्यम् यद्दोषतम् मन्त्रजपम् जहाति स दुर्बलः साध्यवदोऽपि च स्यात् एवम् निशम्य त्रिदशैः प्रहृष्टैरभ्यर्थितो देव गुरुप्रतस्ते स प्राप दैत्यम् यतिरूपधारी प्रत्युद्गतो मन्त्रजपातिसक्तम् स्मितार्द्रमूचे कुशली स बन्धु मित्रो भवान् किम् जगदेकवीर दैत्यस्य ते मन्त्रजपेन किम्यो नूनम् बलिष्ठम् त्वबलम् करोति येनैव देवा अबलाव्रणेषु त्वया जितास्त्वम् स्वहितम् कुरुष्व सन्त्यासिनो मन्त्रजपेन रागद्वेषादिजेतुम् सततम् यतन्ते न त्वम् यतिर्नापि मुमुक्षुरर्थ कामातिसक्तस्य जपेन किं ते एकम् हि मन्त्रम् समुपास्वहे द्वौ तेनासि मित्रम् मम तद्वदामि मन्त्रश्च मे मुक्तिद एव तुभ्यम् वृद्धिम् न दद्यादयमित्यवेहि बृहस्पतावेवमुदीर्य याते सत्यम् तदुक्तम् दितिजो विचिन्त्य क्रमाज्जहौ मन्त्रजपम् सदा हि मूढः परप्रोक्तविनेयबुद्धिः एवम् गुरौ कुर्वति दैत्यभीतैः कृत्वा तपो योगजपाद्वरादि जाम्बूनदेश्वर्यमरैस्तुता त्वम् प्रसादिता प्रादुरभूकृपार्द्रा त्वदेहजातैर्भ्रमरैरनन्तैर्दैत्यः ससैन्यो विफलास्त्रशस्त्रः दृष्टो हतस्त्वम् च नुते प्रसन्ना पश्यत्सु देवेषु तिरोहिताभूः स्वदेहतो वै भ्रमरान् विधात्री त्वम् भ्रामरीति प्रतिता जगत्सु अहो विचित्रास्तव देवि लीलाः नमो नमस्ते भुवनेशि मातः श्रीमात्रे नमः।